ओम शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ओम शांति शांति शांतिः। ओम नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। ओम ओम नमो भगवते वैवस्वताय मृत्यवे ब्रह्म विद्याचार्याय नचिकेतसे च। एकवारं मन्त्राणाम् उच्चारणं कुर्मः। पराञ्चिखानि व्यतृणत् स्वयंभूः आञ्चिखानि व्यतृणः स्वयंभूः तस्मात् परां पश्यति नान्तरात्मन् तस्मात् परां पश्यति नान्तरात्मन् कश्चिद्धीरः प्रत्यगात्मानमैक्षत् आवृत्तचक्षुरमृतत्वमिच्छन् पराचः कामाननुयन्ति बालाः ते मृत्योर्यन्ति विततस्य पाशम् अथ धीरा अमृतत्वं विदित्वा ध्रुवमध्रुवेष्विह न प्रार्थयन्ते येन रूपं रसं गन्धम् शब्दान् स्पर्शांश्च मैथुनान् एतेनैव विजानाति किमत्र परिशिष्यते
किमत्र परिशिष्यते एतद्वै तत्। एतद्वै एतत् एवं द्वितीयस्य अध्यायस्य प्रथमवल्यां प्रथममन्त्रद्वारा अत्र यमराजः अथवा माता श्रुतिः यमराजमुखेन निर्दिशति। स्वाभाविकम् एतदेवमस्ति। देहः स्थूलसूक्ष्मकारणदेहः तत्र एतानि यानि इन्द्रियाणि सन्ति स्वभावतः बहिर्मुखानि भवन्ति, बाह्य विषयान् प्रति गच्छन्ति। यदा अस्माकं मनः बुद्धिः बाह्यं भवति तदा प्रत्यक् यत् आत्मतत्त्वं तस्मात् विपरीतं यत् परं पराक् प्रत्यक्ष पराक्ष अर्थात बहिः तद्विपरीतं पूर्णतः विपरीतम्। अतः वास्तविकतया अहम् आत्मा स्वरूपतः कीदृशः इति तत्र न अवबुध्यते। न अवबुध्यते एतस्य अर्थः एवं नास्ति कदाचिदपि नावबुध्यते, किञ्चिदपि नावबुध्यते, इदानीमपि अवबुध्यते। यतोहि अहम् इति व्यवहारं तु वयं कुर्मः। अतः आत्मनः मूलभूतं यदस्ति आनन्दस्वरूपता, सुखस्वरूपता, ज्ञानस्वरूपता, नित्यता, अजत्वम् अजता, जन्म नास्ति, सर्वविकार राहित्यम्, एतद् यत् आत्मनः मूलभूतमस्ति स्वरूपं तत्स्वरूपं तत्र न परिज्ञायते। तत् विपरीतम् अनात्मनः सर्वमपि स्वरूपम् अधिकृत्य स्वात्मनि तस्य आरोपः क्रियते, सः भावः आनीयते। एतस्मात् कारणात् एव संसारे पतनमस्ति। अतः तस्य मूलम् अत्र निर्दिष्टम्। एतानि इन्द्रियाणि तु स्वभावतः एव सन्ति। अतः किं करणीयम्? इन्द्रियाणामयं स्वभावः इति ज्ञातव्यम्। मम च कः स्वभावः इत्यपि ज्ञातव्यम्। अहं स्वभावतः कः कीदृशः इति। एतदर्थम् एतत् ज्ञातुं किं करणीयमस्ति? आवृत्तचक्षुः इति तेन भवितव्यम्। यदा आवृत्तचक्षुः भवति इत्युक्ते एतानि सर्वाणि इन्द्रियाणि प्रत्यावर्तयति, प्रति आनयति। प्रति आनयति इत्युक्ते प्रत्यक् आत्मानं प्रति विचारयति, स्वरूपम् अवजानाति, अवगच्छति। तदा एव यावत् कालपर्यन्तं स्वरूपबोधः नास्ति तावत् कालपर्यन्तम् अनात्मनः आक्रमणं निरन्तरं स्वरूपे भवति इति अत्र एतत् मूलभूतं प्रथममन्त्रद्वारा निर्दिष्टम्। अस्माभिः किं करणीयं भवति? तत्र यदवशिष्टमासीत् प्रथममन्त्रे आत्मनः मूलभूतं स्वरूपं किम् इति तद् भाष्ये भगवान् भाष्यकारः यच्चाप्नोति यदा दत्ते यच्चात्ति विषयानिह
यच्चास्य संततो भावः तस्मादात्मेति कीर्त्यते इति लिंगपुराणस्य उदाहरणं स्वीकृत्य श्लोकद्वारा आत्मनः स्वरूपम् अत्र निर्दिष्टम्। अर्थात यस्य आत्मनः विषये आवृत्तचक्षुः वयम्, आवृत्तचक्षवः वयम्, आवृत्तचक्षुः अहं वा इति, अहं भवान् भवति इति, सः आत्मा कः इति तदत्र पुनः स्मारयति। इत्युक्ते सः सर्वव्यापकः आत्मा अस्ति। सः सर्वव्यापकः आत्मा, सः एव एतस्य सृष्टेः ब्रह्माण्डस्य जगतः उत्पत्तिस्थितिलय कारणमपि अस्ति। पुनः एतस्मिन् जगति यत्किमपि वयं पश्यामः तस्यैव लीला अस्ति। इत्युक्ते अयं सन्ततः भावः यत्किमपि विद्यते, यत् दृश्यते, यत्किमपि सातत्यम् अनुभूयते, यत्किमपि सृष्टौ विद्यमानं पश्यामः, एतत् सर्वं तस्य एव भावः अस्ति। एवं आत्मनः स्वरूपं निर्दिश्य भगवता भाष्यकारेण सम्यक् विस्तारं कृत्वा पुनः द्वितीयं यत् मन्त्रमस्ति तस्य मन्त्रस्यपि विस्तारं तत्र करोति। द्वितीये मन्त्रे किमस्ति? द्वितीय मन्त्रद्वारा श्रुतिः इदानीम् आत्मनः स्वरूपम्, आत्मा एतस्य अज्ञानस्य मूलं कारणं किमस्ति? इन्द्रियाणां बाह्यता बहिर्मुखता इति सर्वं सूचयित्वा पुनः एतद् ज्ञात्वा अपि यदि वयं विषयेषु एव भवामः तर्हि कीदृशाः वयं? मूर्खाः इति, बालाः इति, मूढाः इति। अतः मूढतां त्यक्त्वा उपदेशं प्राप्य अवगत्य अस्माभिः मनसि निर्णयः करणीयः। कः इति? बाह्य विषयान् प्रति अस्माकं दृष्टिः मास्तु, तदस्माकं कार्याय नास्ति, तत्तु जगत्येव स्थापयति। अस्माभिः तु किं ज्ञातव्यमस्ति? अस्माकं स्वरूपबोधः प्राप्तव्यः अस्ति। तेन एव मुक्तिः, मोक्षः अर्थात संसारात् विमुक्तिः लभ्यते इति। एवं अत्र एकम् अल्टिमेटम दत्तम्, इत्युक्ते एका सूचना दत्ता अस्माकं कृते जागरूकतायै। एतदुक्त्वा अनन्तरं तृतीय मन्त्रद्वारा पुनः वयं यत्किमपि, इत्युक्ते एतद् यत् एषा या सृष्टिः भगवतः लीला कार्यमस्ति तत् वयम् अनुभवन्तः स्मः निरन्तरं। कथम् अनुभवन्तः स्मः? एतैः इन्द्रियैः, अर्थात श्रोत्रेन्द्रियेण शब्दादिविषयाः, तान् विषयान्, चक्षुरिन्द्रियेण रूपादिकं, रसनेन्द्रियेण रसाः, तान् रसान्। एवं एतैः इन्द्रियैः सर्वैः अपि एतद् यत् किमपि अवगम्यते तत्सर्वं कथम् अवगम्यते? एतस्य आत्मनः उपस्थितेः एव, आत्मभावात् एव, आत्मनः सातत्यं यत् सन्ततो भावः अस्ति तस्मादेव, अन्यथा कथमपि अवगन्तुं न शक्यते। तद्विषये वयं बहूनि उदाहरणानि, मृतदेहस्यपि उदाहरणं स्वीकृत्य तत्र अवगतमासीत्। यथा जीवितदेहम् अधिकृत्य पश्यामः, मृतदेहम् अधिकृत्य पश्यामः, देहः अस्ति चेदपि न अवगम्यते। देहं त्यक्त्वा सूक्ष्मदेहम् अधिकृत्य पश्यामः, सूक्ष्मदेहः अस्ति अतृप्तः आत्मा, सः अपि भोगं प्राप्तुं न शक्नोति, भोगार्थं तेन स्थूलदेह प्राप्ति करणीया भवति। अतः केवलं सूक्ष्मदेहः अपि विषयान् भोक्तुं न शक्नोति, स्थूलदेहस्य आश्रयः आवश्यकः। स्थूलदेहः केवलमपि
विषयान् भोक्तुं न शक्नोति। इत्युक्ते यत्र यत्र चैतन्यम् आत्मतत्त्वं तत्र अंतःकरण माध्यमेन व्याप्तमस्ति, अर्थात चितिच्छाया तद माध्यमेन यत्र यत्र अस्ति, चैतन्यस्य छाया इति यदुच्यते तद माध्यमेन यत्र यत्र अस्ति तत्रैव संभवति। अर्थात तत्रापि मूलं किमस्ति, चैतन्यमेव। चैतन्यस्य छायायाः कृते अपि चैतन्यमेव मूलमस्ति। यथा प्रतिबिंबस्य कृते बिंबमेव मूलमस्ति, बिंबं नास्ति चेत् प्रतिबिंबं कथं संभवति। बिंबं तु कथमस्ति, यथा आत्मनः स्वरूप विषय उक्तं सर्वव्यापकं ब्रह्मांडस्य उत्पत्ति स्थिति लय कारकं तदेव। अतः तेन आत्मना एव एते सर्वेपि विषयाः अवगम्यन्ते, तान् विषयान् सर्वान् वयम् अवगच्छामः। इत्युक्ते एकः अपि विषयः तादृशः नास्ति यत् आत्मानं विना केनापि अवगतं स्यात्, न संभवति इति। एवं मंत्रद्वारा सूचितं, सूचयित्वा तत्र उक्तमपि हे नचिकेतः त्वया यत् पृष्टमासीत् तदेतदेव अस्ति, अहं यत् तदेव वदन्नस्मि। यतो हि नचिकेता पूर्वमुक्तवान् आसीत् भवान् अन्यदन्यत् किमपि किमपि वदति तत्सर्वं त्यजतु, मया यत् पृष्टमस्ति तत् वदतु। अतः यमराजः अपि वारं वारम् एतद्वैतत् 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 इति वदति। एतत् तदेव यत् त्वया पृष्टम्, एतत् तदेव यत् त्वया पृष्टम्, अतः एतद्वैतत् इति उक्त्वा किं निर्दिष्टं, त्वया यत् पृष्टं तदेतदेव इति, तदेव आत्मतत्त्वं निर्दिष्टम्। एवं पुनः चतुर्थ मंत्रद्वारा तथा पंचम मंत्रद्वारा अपि सः एव विषयः, आत्मनः विषयः। इत्युक्ते इदानीं इन्द्रियादिभिः कथं सर्वम् अनुभूयते अवगम्यते, तस्य मूलं किं कारणं किम् इति उक्तं। तस्य मूलं चैतन्यम् आत्मा एव। परन्तु इदानीम् अहं वैयक्तिकं मम अवस्थाम् अधिकृत्य पश्यामि चेत्, अतः तत्र माम अधिकृत्य मम देहम् अधिकृत्य अपि यदि हम विचारं करोमि पश्यामि, अवस्था दृष्ट्या अपि तदेव आत्मा सर्वेषां मूलम् अस्ति इति एतं विषयं पुनः निर्दिशति श्रुतिः। यद्यपि उक्तं भिन्नरीत्या उक्तं बहुवारम् उक्तं, तथापि श्रुतिः वदन्नस्ति तर्हि तस्य कारणं किम् इति निर्दिशति। अत्र भगवान् भाष्यकारः भाष्ये एका पंक्ति अस्ति। पूर्वमन्त्रः समाप्तः किल? समाप्तः अस्ति। चतुर्थः एव मन्त्रः खलु। अतिसूक्ष्मत्वात् दुर्विज्ञेयमिति मत्वा दुर्विज्ञेयम् इति मत्वा एतमेव अर्थं पुनः पुनः आह। एतमेव अर्थं पुनः पुनः आह। अतिसूक्ष्मत्वात्, यतो हि एतद् ब्रह्मात्मतत्त्वं चैतन्यम् अतिसूक्ष्ममस्ति। एतस्मिन् विषये अस्माभिः बहुवारं विवरितं चिन्तितम्। अतः अतिसूक्ष्ममस्ति, तस्मात् अवगन्तुं न तथा सरलम्। इत्युक्ते सरलतया अवगन्तुं न शक्यते। अतः दुस्तरेण विज्ञेयमस्ति, सरलेन विज्ञेयं नास्ति। दुर्विज्ञेयम् इत्युक्ते दुस्तरेण विज्ञेयं दुर्विज्ञेयं, दुस्तरेण विज्ञेयमस्ति। इत्युक्ते परिश्रमः अपेक्षितः भवति एतदात्मतत्त्वम् अवगन्तुम्। इत्युक्ते नावगम्यते इति नास्ति, अवगम्यते, परन्तु तदर्थं प्रयासः
प्रयत्नः, निष्ठा, दृढ़ता, चिन्तनम्, एतत् सर्वमपि आवश्यकं भवति। वारं वारं विचारः आवश्यकः भवति। अतः वारं वारम् एतत् श्रोतव्यम् इति मत्वा पुनः एतमेव अर्थम्, अर्थात् भिन्नैः शब्दैः भिन्नरीत्या वारं वारं यथा उपदिश्यते तथा पुनः उपदिशति श्रुतिः यमराजमुखेन। मन्त्रमुच्चारयामः। स्वप्नान्तं जागरितान्तं स्वप्नान्तं जागरितान्तं चोभौ येनानुपश्यति येनानुपश्यति महान्तं विभुमात्मानं तं विभुमात्मानं मत्वा धीरो न शोचति। मत्वा धीरो न शोचति। स्वप्नान्तं जागरितान्तं चोभौ येनानुपश्यति महान्तं विभुमात्मानं मत्वा धीरो न शोचति। स्वप्नान्तं जागरितान्तं च उभौ येन अनुपश्यति महान्तं विभुम् आत्मानं मत्वा धीरः न शोचति। पदच्छेदः। अन्वयं पश्यामः। स्वप्नान्तं जागरितान्तम् उभौ च अथवा स्वप्नान्तं जागरितान्तं च उभौ येन अनुपश्यति महान्तं विभुम् आत्मानं मत्वा धीरः न शोचति। अन्वयः। स्वप्नान्तं स्वप्नान्तम् इत्युक्ते स्वप्नमध्यं स्वप्नमध्ये प्राप्तं दृष्टम् इति स्वप्नान्तम्। अन्तः स्वप्नस्य अन्तः इति अर्थात् स्वप्नमध्ये। स्वप्नान्तम् अर्थात् स्वप्नमध्यं स्वप्नमध्ये स्वप्ने घटितम् इति भावः। जागरितान्तं जागरितमध्यम् इत्युक्ते जाग्रदवस्थायां जाग्रदव्यवहारः इति। उभौ च अर्थात् उभयमपि द्वयमपि। अनुपश्यति अनुपश्यति इत्युक्ते अवलोकयति। पश्यति अनुपश्यति एकवारमेव पश्यति इति नास्ति। पुनः पुनः जाग्रदवस्थायां पुनः पुनः भिन्न भिन्न विषयाः। अतः अनु इति उपसर्गः प्रदत्तः। अनु पश्यति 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 एकनन्तरम् एकम्। अनुपश्यति अनुपश्यति अर्थात् अवलोकयति। महान्तं महान्तं इत्युक्ते आत्मा एव अस्ति। तमात्मानमेव अत्र सूचयति। इत्युक्ते सर्वाधिष्ठानं सर्वस्य अधिष्ठान रूपं विराट परमात्मानम् इत्यर्थः। विभुम् विभुम् इत्युक्ते व्यापकम्। आत्मानम् आत्मानम् इत्युक्ते स्वात्मानम् इत्युक्ते आत्मत्वेन स्वम्। आत्मानम् आत्मत्वेन स्वम् इति। मत्वा मत्वा इत्युक्ते विज्ञाय बुद्ध्वा इत्यर्थः। धीरः विवेकी न शोचति न शोचति अर्थात् शोकादिभिः मुक्तः भवति शोकरहितः भवति इत्यर्थः। एवं सामान्यतः
किमस्ति अस्माकं सर्वेषां व्यवहारः निर्दिष्टः भवति। इदानीम् अस्माकम् एषा अवस्था इत्युक्ते यत्र वयं सर्वं व्यवहारं कुर्मः। प्रत्यक्षम् अहम् इदानीं वदन्नस्मि, भवन्तः शृण्वन्ति। अहं यत् वदामि तस्य विचारं कुर्वन्ति, उच्चारणं कुर्मः अथवा उच्चारणं कारयामि चेत् वयम् उच्चारणं कुर्मः। एतत् इदानीम् इत्युक्ते उत्थानतः आरभ्य निद्रापर्यन्तम् अयं व्यवहारः जागृत अवस्थायाः व्यवहारः भवति। अस्माकं सर्वेषां त्रिधा अवस्थाः भवन्ति। त्रिधा इत्युक्ते जागृतावस्था, स्वप्नावस्था, सुषुप्त्यवस्था। त्रिषु अवस्थासु कश्चन भेदः अस्ति। जागृत अवस्थायाः ये व्यवहाराः सन्ति तान् व्यवहारान् वयं वास्तविकमिति चिन्तयामः। अतः वचनं दत्तं चेत् पालनीयम्। रघुकुल रीति सदा चली आई, प्राण जाय पर वचन न जाई इति रघुवंशस्य कथनं तुलसीदासेन उक्तं। सा रीतिः इदानीमपि वयम् उदाहरणरूपेण तदेव वदामः। रघुकुल रीति सदा चली आई इत्युक्ते यद्वचनं दत्तं तत् पालनीयम्। मया दत्तं चेत् मया पालनीयं, त्वया दत्तं चेत् त्वया पालनीयम्। अतः एवं एते सर्वेपि व्यवहाराः कस्याः अवस्थायाः व्यवहाराः सन्ति? जागृत अवस्थायाः व्यवहाराः सन्ति। बहु वक्तव्यं नास्ति। एषा अवस्था अस्माकं सर्वेषां कृते स्पष्टा अस्ति। तथैव अपरा एका अवस्था भवति स्वप्नावस्था। इत्युक्ते यदा मनुष्यः श्रान्तः भवति तदा देहस्य विश्रामं कर्तुमिच्छति, दातुमिच्छति देहाय। अतः विश्रामार्थं निद्रां करोति। यदा निद्रां करोति तदा निद्रायां कदाचित् पूर्णतः निद्रा न भवति। तस्मिन् समये इत्युक्ते अर्धनिद्रा इव, अपक्वनिद्रा इव किं भवति? इन्द्रियाणि सर्वाणि लयं प्राप्नुवन्ति। इत्युक्ते स्वस्व कारणे तिष्ठन्ति, परन्तु मनः तस्मिन् समये लयं न प्राप्नोति। अतः मनः एव पुनः रचनां करोति एकस्य जगतः एव। कीदृशी रचना? इत्युक्ते तस्मिन् समये वयमेव ब्रह्म। यथा सृष्टेः रचयिता ब्रह्म यदा सृष्टिं करोति तदा किं करोति? पूर्वं कीदृशमासीत् इति विचारयति। आता पूर्वमकल्पयत् इत्युक्ते पूर्वं कीदृशमासीत् तस्य विचारं करोति। या तस्य विचारं करोति तदनुसारं सृष्टिः भवति। अत्र निद्रावस्थायां वयं सर्वे ब्रह्म। अतः तत्र मनः किं किं विचारयति तत्सर्वं तत्र सृष्टं भवति। परन्तु कीदृशं? नूतनं किमपि नास्ति, पूर्वम् अकल्पयत्। तथैव इत्युक्ते जागृत व्यवहारे यदासीत् तत्त्वबोधे पठितं भवद्भिः। जागृत व्यवहारे यदस्ति यदासीत् तदेव अत्र पुनः कल्पयति। अतः
मुखानि अपि प्रायः परिचितानि भवन्ति। यदि केवलं सम्मर्दम् इच्छति तर्हि कानिचन परिचितानि मुखानि वा अन्यानि सर्वाणि अपरिचितानि। यथा वयं मेलायां सर्वान् जनान् पश्यामः तथैव, परन्तु मनुष्यरूपेण परिचितं, पशुरूपेण परिचितम् इति भवति। अतः तस्य तथैव तद्रूपं भवति। परं तस्मिन् समये यत्किमपि दृष्टं अथवा पश्यन् भवति, अनुभवन् भवति, तस्य स्मृतिः तु तिष्ठति, परं पुनः जागरणानन्तरं तत्सर्वं तु न तिष्ठति। अतः वयं किं वदामः? स्वप्नः इत्युक्ते सत्यम् इति नानुभवामः, मिथ्या एव अनुभूतिः भवति तस्मिन् समये। परं जाग्रत अवस्थायां किमस्ति तथा वयं न चिन्तयामः। किं चिन्तयामः? एतत्तु वास्तविकम्। अतः वास्तविकव्यवहारः भवति। कदाचित् बहवः स्वप्नावस्थायामपि पूर्वदृष्टस्वप्नमेव अग्रे पुनः चालयन्ति। तदा तस्मिन् समये तेषां कृते तु तत् सर्वं सत्यमेव। अतः स्वकाले सत्यवत् भाति सत् भवेत्। तस्मिन् काले यदा स्वप्नं पश्यति तदा सत्यमित्येव प्रतीयते। यदा जागृतः भवति जागरणानन्तरम् असत्यवत् इत्युक्ते असत् इति भवति। एवमेव स्वप्नकाले जागृत व्यवहाराः अपि तत्र सन्ति न सन्ति तेपि मिथ्या एव। अस्तु, एषः एकः अपरः विषयः। परन्तु जागृत अवस्थायां सर्वं वयं यथा यत् यत् कृतं तस्य बोधः भवति, ज्ञानं भवति। अतः कश्चन ऋणं स्वीकृतवान् आसीत्, आगत्य यदा प्रत्यर्पयति आनन्दः भवति खलु। यदि बोधः नास्ति चेत् आनन्दः कथं भवेत्? एवं सर्वेपि व्यवहाराः सन्ति, तेषां सर्वेषां व्यवहाराणां बोधः भवति। स्वप्नावस्थायामपि बोधः भवति। इदानीं जागृत अवस्थायाः बोधकर्ता, स्वप्नावस्थायाः बोधकर्ता पृथक् अस्ति वा अथवा एकः एव? विषयाः तु पृथक् सन्ति। जागृत अवस्थायाः विषयाः स्वप्नावस्थायां कार्याय न भवन्ति, स्वप्नावस्थायाः विषयाः जागृत अवस्थायां कार्याय न भवन्ति। एवमेव स्वप्नावस्थायां यः बोधकर्ता अस्ति सः जागृत अवस्थायां नास्ति इति अस्ति। यथा विषयाः न सन्ति तथैव सः बोधः अपि नास्ति। यदि नास्ति तर्हि वयं कथं स्मरामः, कथं वदामः? अद्य मया स्वप्ने एवं दृष्टम्। केन दृष्टम्? मया। जागृत अवस्थायाम् अद्य मया एवं कृतम्, एतावदर्जितम्, एतत् कृत्वा आगतम्, एतत् कार्यं सम्पादितम्। केन उच्यते? केन कृतम् एतत्? मया। जागृत अवस्थायामपि मया कृतम्, स्वप्नावस्थायामपि मया कृतम्। भवतु न, स्वप्नावस्थायाः विषयाः जागृत अवस्थायां कार्याय न भवन्ति, जागृत अवस्थायाः विषयाः स्वप्नावस्थायां कार्याय न भवन्ति। सम्यक् भोजनं कृत्वा शयनं करोति, क्षणमात्रमेव बुभुक्षितः भवति, स्वप्ने भोजनस्य अन्वेषणं करोति। किमर्थं? भुक्त्वा एव शयनं कृतमस्ति, तथापि इतोपि उदरे अस्ति, परन्तु बुभुक्षितः। यतोहि जागृत अवस्थायाः विषयाः स्वप्नावस्थायां कार्याय न भवन्ति। यावदपि धनमस्ति सः स्वप्नावस्थायां तु धनस्य अन्वेषणम् एव करोति। जागृत अवस्थायाम् अकिञ्चन किञ्चिदपि धनं नास्ति, भिक्षुकः अस्ति, स्वप्नावस्थायां सः राजा इति चिन्तयितुं शक्नोति, द्रष्टुं शक्नोति स्वात्मानम्। अतः ते विषयाः परस्परं, जागृत विषयाः स्वप्ने, स्वप्न विषयाः जागृत अवस्थायां यद्यपि कार्याय न सन्ति, परन्तु
यः द्रष्टा अस्ति जागृत विषयानां स्वप्न विषयानां सः तु फोक् नास्ति, मिथ्या नास्ति, सः तु अहमेव इति तस्य अनुभूतिः अस्ति। एतमेव अंशमत्र निर्दिशति। भाष्यं पश्यामः। स्वप्नान्तं स्वप्नमध्यं स्वप्नविज्ञेयम् इत्यर्थः। स्वप्नान्तं स्वप्नमध्यं स्वप्नविज्ञेयम् इत्यतः। तथा जागरितान्तं जागरितमध्यं जागरितविज्ञेयं च। तथा जागरितान्तं जागरितमध्यं जागरितविज्ञेयं च। उभौ स्वप्नजागरितान्तौ उभौ स्वप्नजागरितान्तौ येन आत्मना अनुपश्यति लोकः। येन आत्मना अनुपश्यति लोकः। इति सर्वं पूर्ववत्। इति सर्वं पूर्ववत्। तं महान्तं विभुम् आत्मानं मत्वा अवगम्य। महान्तं विभुम् तं आत्मानं महान्तं विभुम् आत्मानं मत्वा अवगम्य अवगम्य आत्मभावेन साक्षात् अहम् अस्मि आत्मभावेन साक्षात् अहम् अस्मि परम् आत्मा इति। परम् आत्मा इति। धीरः न शोचति। धीरः न शोचति। सरलमस्ति। स्वप्नान्तं स्वप्नान्तम् अर्थात् स्वप्नमध्यम् इत्युक्ते स्वप्नमध्ये स्वप्नमध्ये यत्किमपि दृष्टं यत् दृष्टं तद् दृश्यं तत् किमस्ति विज्ञेयम् विज्ञातुं योग्यं विज्ञेयं ज्ञातुं योग्यं यत्किमपि ज्ञातुं योग्यं तत्सर्वं विज्ञातमिति तत् विज्ञेयम् इत्यर्थः। अर्थात स्वप्ने वयं यद् यत् किमपि पश्यामः, यदि स्वप्ने आइस्क्रीम पश्यामः तस्य आनन्दं स्वीकुर्मः, यदि स्वप्ने कुत्रचित् विवाहं गच्छामः तत्र सर्वैः सह मिलामः अनुभवामः, स्वप्ने यदि आपणं गच्छामः क्रयणादिकं कुर्मः, कार्यालये भवामः कार्यं कुर्मः, अस्माकं यत्र यत्र व्यापारे अथवा गृहे पाकशालायां वा मित्रैः सह अथवा भ्रमणार्थं गच्छामः कुत्रचित् तत्सर्वमपि यत्किमपि अवगतं भवति, अर्थात् तत्सर्वं विज्ञेयमिति। तदेव स्वप्नान्तम् अर्थात् स्वप्न संसारे यत्किमपि अस्माभिः अनुभूतं भवति तत्सर्वम्। तथा च जागरितान्तम्, जागरितान्तम् इत्युक्ते जाग्रद अवस्थायां यत्किमपि अस्माभिः जागरित मध्यम अर्थात जागरित विज्ञेयम् इत्युक्ते जाग्रद अवस्थायां। तात्पर्यं किं? स्वप्नावस्थायाः व्यवहाराः जाग्रद अवस्थायाः व्यवहाराः, व्यवहारद्वयं पृथक् अस्ति, विषयेषु समानता अस्ति तथापि विषयेषु मिथ्या सत्यमिति द्वयोः भावभेदः अस्ति। यद्यपि यथा स्वप्नावस्थायाः विषयाः मिथ्या सन्ति, मिथ्या तथैव जागृत अवस्थायाः अपि सन्ति। यदि जागृत अवस्थायाः विषयाः मिथ्या इत्युक्ते एते विषयाः सर्वे यदि सत्यं तर्हि स्वप्नावस्थायामपि तदेव भवेयुः, परन्तु न सन्ति। इत्युक्ते भोजनं कृत्वा शयनं कृतं चेत् बुभुक्षितः न भवेत्, भवने शयनं कृतं चेत् वने न भवेत्, गृहे शयनं कृतं चेत् मार्गे न भवेत्, परन्तु दृश्यते। अर्थात तस्य तात्पर्यं किमस्ति? जागृत अवस्थायाः विषयाः स्वप्ने मिथ्या एव, तद्वत् स्वप्नावस्थायाः विषयाः यथा
जाग्रद अवस्थायां मिथ्या इति उभयमपि मिथ्या एव अस्ति इति बोधयितुं कदाचित् भगवान् स्वप्नावस्थां दत्तवान् स्यात्। अन्यथा कदाचित् स्वप्नाः न स्युः तर्हि बोधः अपि कथं भवेत् विषयद्वयमपि मिथ्या इति। अस्तु, आहत्य तात्पर्यं किमस्ति? जाग्रद अवस्थायां यः कश्चन अनुभवः भवति, स्वप्नावस्थायामपि यः कश्चन अनुभवः भवति, उभौ अपि, उभौ अर्थात् स्वप्नावस्थायाः विषयाः जाग्रद अवस्थायाः विषयाः एतौ द्वौ उभौ कः पश्यति? अहं पश्यामि। अहम् इत्युक्ते अहमात्मा। अनुपश्यति, अनुपश्यति इत्युक्ते सर्वान् विषयान् पश्यति। एकम् अनुभवति, अपरं च अनुभवति, तदपरं च अनुभवति, ततः परं च अनुभवति, सर्वान् विषयान् सः अनुभवति इति अनुपश्यति। कः अनुपश्यति? भगवान् भाष्यकारः वदति केवलं भवान् अनुपश्यति इति नास्ति, अहम् अनुपश्यामि पश्यामि इति नास्ति। लोकः सर्वः अपि सर्वेपि अनुपश्यन्ति इति सर्वं पूर्ववत् इत्युक्ते यथा जाग्रद अवस्थायाः स्वप्नावस्थायाः इति एतत् सर्वमपि अनुपश्यति सर्वान् विषयान्। एवम् एषः यः अयम् आत्मा एतान् सर्वान् विषयान् अनुपश्यति सः एव महान् आत्मा। सः कीदृशः अस्ति? विभुः, व्यापकः इत्युक्ते मयि त्वयि सर्वेषु उपाधिदृष्ट्या पृथक् पृथक् अनुभूयमानेषु सः एव अयमात्मा। त्वयि तव रूपेण, मयि मम रूपेण सर्वमपि अनुभवति। अतः अयं महान्, महान्तम् द्वितीयान्तम् अस्ति, अतः महान्तं विभुम् आत्मानं मत्वा सम्यक् ज्ञात्वा इत्युक्ते यथा पूर्वमुक्तं येन रूपं रसम् इत्यादिकं सर्वं निर्दिष्टं। जागृत व्यवहाराः सर्वे यथा सर्वान् जागृत व्यवहारान् अनुभवामः तथैव सर्वान् स्वप्न विषयान् व्यवहारान् अपि अनुभवामः। आहत्य विषयेषु वैचित्र्यं वैपरीत्यम् अस्ति, परन्तु अनुभोक्ता यः अस्ति, अनुभविता यः अस्ति, तेषु द्रष्टा यः अस्ति, तेषु वैचित्र्यम् अथवा वैपरीत्यं किमपि नास्ति। तद् यत् अहम् इत्युक्ते तदेव ब्रह्म, तदेव चैतन्यम्। अतः तदेव महान् विभुः आत्मा तम् एतं महान्तं विभुम् आत्मानं मत्वा। मत्वा इत्युक्ते तदहमेव इति। तथा उच्यते चैतन्यम् इत्युक्ते ब्रह्म। उच्यते खलु चैतन्यं ब्रह्म। चैतन्यम् इत्युक्ते ब्रह्म अथवा ब्रह्म इत्युक्ते चेतना। ब्रह्म इत्युक्ते चैतन्यं, चैतन्यम् इत्युक्ते आत्मा, आत्मा इत्युक्ते अहम्। एवं यदि तस्य कनेक्शन पश्यति तर्हि स्पष्टं भवति। तदेव इत्युक्ते यः एतान् सर्वान् विषयान् जानाति। यद्यपि ज्ञातुं करणानि पृथक् सन्ति, इन्द्रियादीनि सन्ति, नेत्रम् इत्यादिकम् अस्ति, परन्तु तैः करणैः अपि यः जानाति। कदाचित् इन्द्रियादीनि न सन्ति, यथा स्वप्नावस्था। जाग्रत अवस्थायाम् इन्द्रियाणि सन्ति, इन्द्रियादिभिः व्यवहारः ज्ञायते, परन्तु स्वप्नावस्थायाम् इन्द्रियाणि न सन्ति। इन्द्रियैः विरहितमपि, इन्द्रियैः रहितमपि अयम् आत्मा सर्वान् विषयान् अवगच्छति। अतः अयम् आत्मा एतादृशः सः अहमेव इति अवगम्य मत्वा इत्युक्ते आत्मत्वेन तदहमेव इति। तदहमेव इत्युक्ते स्थूल सूक्ष्म देह युक्तः अहमिति न,
स्थूल देहस्य व्यवहारान् सर्वान् सूक्ष्म देहस्य व्यवहारान् सर्वान् स्थूल देहं सूक्ष्म देहं सर्वमपि अहं पश्यामि सर्वेषामपि गुणधर्माणाम् अहं ज्ञाता अस्मि क्रियाणामपि ज्ञाता अस्मि तादृशः अहम् इति आत्मभावेन साक्षात् अहम् अस्मि इति साक्षात् अहम् अस्मि इत्युक्ते परम आत्मा परमात्मा इत्युक्ते यथा आत्मा परमात्मा इति वदामः चेत् आत्मा इति जीवः परमात्मा इत्युक्ते ईश्वरः सः अर्थः अत्र स्वीकरणीयः नास्ति परम आत्मा इत्युक्ते आदौ इन्द्रियमधिकृत्य देहमधिकृत्य अहमिति चिन्तयति अतः आत्मा देहसहितमिति आत्मा देहस्य बोधः अभवत् नाहं देहः इदानीम् इन्द्रियाणि अधिकृत्य अतः एकैकम् इन्द्रियम् अधिकृत्य आत्मा इति पुनः नाहम् इन्द्रियाणि इति बोधः मनः अधिकृत्य आत्मा इति नाहं मनः इति बोधः अतः बुद्धिरिति बुद्धिमधिकृत्य आत्मा नाहं बुद्धिरिति बोधः एवं कृत्वा कृत्वा एकैकम् आत्मानं पूर्वम् इन्द्रियादिकमधिकृत्य यदहं चिन्तयामि स्म तत्सर्वम् इदानीं गतम् अतः ततोपि परम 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 इत्युक्ते सर्वेषां यद्यपि यथा अहम् आत्मानम् इति विचारयामि इन्द्रियं यदि स्वतंत्रतया विचारयति चेत् इन्द्रियस्य आत्मा कः देहमधिकृत्य प्रसादः चिन्तयति चेत् प्रसादस्य आत्मा इति कः इति चिन्तयति चेत् इदानीम् एकम् इन्द्रियम् अधिकृत्य चिन्तयति चेत् इन्द्रियस्य आत्मा कः इत्युक्ते येन सर्वं कर्तुं शक्यते इन्द्रियम् अपि व्यवहारार्थं सामर्थ्यं शक्तिं यस्मात् प्राप्नोति येन इन्द्रिय व्यवहारः संभवति तदेव तस्य आत्मा अतः इन्द्रियाणामपि आत्मा चैतन्यम् तानि इन्द्रियाणि सर्वाणि मम सूक्ष्मत्वेन सन्ति सूक्ष्मतेः अतः तदधिकृत्य अहमेव व्यवहारं करोमि खलु उदाहरणं यथा अहं यदि श्रोतुं न शक्नोमि तर्हि किं वदामि बधिरः अहं बधिरः अहम् अन्धः इन्द्रियाणि अधिकृत्य व्यवहारः क्रियते बुद्धिमधिकृत्य व्यवहारः क्रियते अतः तद् यत् अहं तत् किमस्ति तदेव परम आत्मा अतः परम आत्मा इति मत्वा धीरः विवेकी न शोचति एवं ज्ञातं चेत् तस्य शोकादिकं किमपि न भवति तस्य कारणं न भवति इत्यर्थः स्पष्टम् किंच किञ्च अर्थात् इतोपि अत्र सूचयति किंच इत्युक्ते इतोपि अग्रे एतमेव आत्मानं निरूपयितुम् अत्र प्रकरणस्य आरम्भः अस्ति मन्त्रं पश्यामः य इमं मध्वदं वेद य मद्भदं वेद आत्मानं जीवमन्तिकात् आत्मानं जीवमन्तिकात् ईशानं भूतभव्यस्य ईशानं भूतभव्यस्य भूतभव्यस्य न ततो विजुगुप्सते ततो विजुगुप्सते एतद्वै तत् एतत् इमं मद्भदं वेद आत्मानं जीवमन्तिकात् ईशानं भूतभव्यस्य न ततो ततो विजुगुप्सते एतद्वैतत् यः इमं मध्वदं वेद आत्मानं जीवम् अन्तिकात्
ईशानं भूतभव्यस्य न ततः विजुगुप्सते एतत् वै तत् इति पदच्छेदः। यः इमं मध्वदं जीवम् आत्मानम् अन्तिकात् वेद। अन्वयक्रमः। यः इमं मध्वदं जीवम् आत्मानम् अन्तिकात् वेद भूतभव्यस्य ईशानम् ततः न विजुगुप्सते एतत् वै तत्। वेद इति क्रियापदं पुनः स्वीकरणीयम्। अत्र अध्याहार्थव्यं भवति। भूतभव्यस्य ईशानं वेद द्विवारम्। एकं यः इमं मध्वदं जीवम् आत्मानम् अन्तिकात्। भूतभव्यस्य ईशानं वेद एकवारमेव क्रियापदं स्वीकुर्मः। भूतभव्यस्य ईशानं वेद न ततः विजुगुप्सते। यः अस्ति अतः सः इति अध्याहार्थव्यम्। यः सः न ततः विजुगुप्सते एतत् वै तत् इति पदच्छेदं पश्यामः। यः इत्युक्ते यः धीरः। पूर्वं धीरः इति उक्तं। धीरः इत्युक्ते मुमुक्षुः साधकः इत्युक्ते भवान् भवती अहम् इत्यर्थः। पुरुषः। इमम् इमम् इत्युक्ते इदम्। इदम् आत्मचैतन्यम् अर्थात् एतम् आत्मानम् इत्यर्थः। इत्युक्ते अयं जीवः। यः अयं जीवः स्वप्नव्यवहारं सर्वं पश्यति स्वप्नान्तं पश्यति जागरितान्तं च पश्यति सः अयं जीवः। सः जीवः इति इमम् एतस्य अर्थः। मध्वदम् मध्वदम् इत्युक्ते कर्मफल भुजम्। कर्मफल भुक् भोक्ता द्वितीयान्तं कर्मफल भुजम् इत्युक्ते यः प्रमाता अस्ति ज्ञाता ज्ञातारं प्रमातारम् इत्यर्थः। जीवम् जीवम् इत्युक्ते देहधारिणम्। आत्मानम् अर्थात स्वात्मानम् स्वम्। अन्तिकात् समीपे। अन्तिकम् अर्थात समीपे समीपात्। समीपात् इत्युक्ते जीवः अत्र अस्ति आत्मा अत्र परमात्मा कुत्र? ईश्वरः अत्र अस्ति। अत्र अस्ति। संस्कृत भाषायां पाठन समय सर्वत्र इति पाठयामः। किं किं सर्वत्र इति अस्ति यदा अनुवादस्य अभ्यास यदा वाक्यस्य अभ्यासं कारयामः तदा ईश्वरः सर्वत्र अस्ति। सर्वत्र अस्ति इत्युक्ते ईश्वरः सर्वत्र अस्ति। ये सम्भाषणं पाठितवन्तः ते स्मरेयुः। ईश्वरः सर्वत्र अस्ति। सर्वत्र अस्ति इत्युक्ते सर्वत्र इति कथन समये अपि यदि ईश्वरः अस्ति तर्हि एवं कुर्मः। वायुः सर्वत्र अस्ति। वायुः सर्वत्र अस्ति ईश्वरः सर्वत्र अस्ति। कुत्र अस्ति? उपरि कुत्रचित् अस्ति। अर्थात् अत्र तत्र इति अभवत् दूरे न। श्रुतिः किं वदति? अन्तिकात् इत्युक्ते अत्यन्तं समीपे इति। अन्तःवर्तित्वेन इति भावः। एवं भूतभव्यस्य अर्थात् कालत्रयस्य भूतस्य भूतकालस्य भव्यस्य भविष्यकालस्य मध्ये यद अवशिष्टं वर्तमानः तदपि स्वीकरणीयम्। अर्थात् वर्तमानस्यपि कालत्रयस्य भूतभव्यस्य ईशानम्। ईशानम् इत्युक्ते ईशितारम्
ईश्वरम परमेश्वरम। यदि ईश्वरम परमेश्वरम इत्युक्ते सर्व जगत दृष्ट्या, यदि अहम स्वात्मानं स्वीकृत्य पश्यामः तर्हि अंतर्यामित्वेन, अतः अंतर्यामिनं वेद विजानाति, ततः न विजुगुप्सते, ततः तस्मात् तस्मात् ज्ञानात् न विजुगुप्सते इत्युक्ते गोपायितुम् आत्मानं गोपायितुं नेच्छति इत्युक्ते, गोपायितुं नेच्छति इत्युक्ते इदानीं सर्वेषां व्यवहारः कीदृशः अस्ति? अहम् इति उच्यते चेत् अहं कः, भवान् कः, भवती कः इति अहं पृच्छामि चेत् किम् उत्तरम् आगच्छति? नाम आगच्छति खलु। नाम इत्युक्ते देहस्य। तदा कः अर्थः? सन्न्यासधारणानन्तरं बहवः मां पृच्छन्ति। किं पृच्छन्ति? भवतः ग्रामः कः, भवतः कुलं किं, कुत्र भवतः जन्म अभवत्, भवतः जन्मदिनाङ्कः कः इत्यादिकं पृच्छन्ति। इदानीं सन्यासी अहं तत् सर्वं वक्तुं न इच्छामि, अतः किं करणीयं भवति? किं भोः त्यजतु, किमस्ति सन्यासिनां किम् इत्युक्ते अहं गोपायितुम् इच्छामि। इदानीम् एतत् सामान्यः जनः कश्चन पृष्टवान्, कश्चन विशिष्टः पृच्छति चेत् किं वक्तव्यम्? कश्चन विशिष्टः, अहम् अमेरिकाम् आगच्छामि, तत्र कश्चन पृच्छति, विशिष्टः, सामान्यानां कृते भवति, विशिष्टः कथं पृच्छति? कुत्र? भारते अभवत् इति वदति। भारते अभवत् इति उत्तरं किमस्ति? अहं मम जन्मस्थानं गोपायितुम् इत्युक्ते वक्तुं न इच्छामि इति खलु। तत्र तु बोधपूर्वकं व्यवहारः। अस्माकं सर्वेषां व्यवहारः अज्ञानेन वा बोधेन वा अवगन्तुं शक्नुमः। अस्मान् कश्चन पृच्छति भवान् कः, तर्हि किं वदामः? अहं सोनाली, अहं विवेकः, अहम् अमुकः इति। अहम् अमुकः सोनाली विवेकः इति वदति चेत् आत्मा सोनाली अस्ति? नैव। आत्मा विवेकः अस्ति? नैव। देहम् अधिकृत्य अहम् इत्युक्ते अहं मम स्वात्मानं कुत्र स्थापितवान् अस्मि? देहे, एतस्मिन् नाम्नि तत्र स्थापयित्वा केवलं नाम प्रकटनं करोति। अतः तमेव अर्थम् अधिकृत्य वदति। यदि एवं कश्चन अस्ति चेत्, यः बोद्धः अवगन्तः अस्ति चेत् सः किं वदति? सः आत्मानम् एवं गोपायितुं न इच्छति इत्युक्ते सः तस्मिन् समये एतादृशं किमपि व्यवहारं न करोति इत्यर्थः। कीदृशः व्यवहारः? शुद्धात्मतत्त्वरूपेण तस्य व्यवहारः भवति इत्युक्ते तस्मिन् समये सामान्यमर्थं स्वीकुर्मः चेत् निश्चलं व्यवहारः, निष्कपटं व्यवहारः, सत्यवचनं, सत्यभाषणम् इत्यादि अंशान् सर्वान् आत्मनः मूलभूतं यत् स्वरूपम् अस्ति तदेव तस्य व्यवहारे भवति इत्यर्थः। एवं यः जानाति इति सामान्यः अर्थः भवत्। इदानीं मन्त्रस्य अर्थं पश्यामः। भाष्यं। यः कश्चित् इमं मध्वतं कर्मफलभुजं जीवं जीवं प्राणादिकलापस्य धारयितारम् आत्मानं वेद विजानाति अन्तिकात् अन्तिके समीपे ईशितारम् भूतभव्यस्य कालत्रयस्य
ततः तद्विज्ञानात् ततः तत्विज्ञानात् ऊर्ध्वम् आत्मानं ऊर्ध्वम् आत्मानं न विजुगुप्सते न गोपायितुम् इच्छते न विजुगुप्सते गोपायितुम् इच्छति अभयप्राप्तत्वात् प्राप्तत्वात् एतस्य अर्थम् अनन्तरं पश्यामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः स्वामी। धन्यवादः स्वामी। धन्यवादः स्वामी, नमो नमः। धन्यवादः धन्यवादः स्वामीजी। धन्यवादः स्वामीजी। इदानीं नमस्ते महोदय, मम एक संशयः वर्तते अत्र। किम् इत्युक्ते सूक्ष्मदेहः भोगं कर्तुं न शक्नोति, अतः भोगं प्राप्तुं न शक्नोति, अतः वयं जन्म प्राप्तवन्तः। इदानीं स्थूलरूपं स्वीकृत्य एव भोगः भवति इति व्याख्या कृता भवद्भिः। एवं सर्वम् अस्ति एव। एवं चेत् स्थूलरूपेण वयं भोगं प्राप्तवन्तः, पुनः किमर्थं स्थूलरूपेण स्वर्गलोकप्राप्ति वा नरकलोकप्राप्ति वा? एवमपि मम संशयः, स्थूलरूपेण तादृश अनुभवप्राप्तिः भवति चेत् पुनः किमर्थं स्थूल देहस्य आवश्यकता अस्ति? स्वर्गलोकस्य विषयः सूक्ष्मविषयः इति कुत्र उच्यते? स्वर्गलोकस्य भोगं प्राप्तुं स्वर्गलोकस्य देहः प्राप्तव्यः। स्वर्गलोकस्य देहः कः इति, तत्र प्रकाशरूपदेहः अस्ति, अतः द्विलोकः उच्यते। यथा वरुणदेहः अस्ति, अर्थात् जलीयप्रधानम्, एवं सर्वस्य देहस्य तत्तद् लोकानुसारं देहस्य प्राप्तिः भवति, अतः तत्प्राप्त्यनन्तरमेव भोगः। तावदेव न, यमलोकं गत्वा अपि यदा यमः अपि दण्डनं करोति तदा तदनुसारं तत्र तस्य आत्मनः देहः भवति। देहं विना भोगः न शक्यते, अतः तत्त्वबोधे स्पष्टमागतमासीत्। स्थूल सूक्ष्मयोः मध्ये भवती पश्यतु, केवलम् अहम् इदानीं निर्दिशामि। स्थूल सूक्ष्मयोः मध्ये एकः देहः भोगस्य कृते साधनं भवति, एकः देहः भोगस्य कृते आयतनं भवति। एकवारं परिशीलयतु। विषयाः एवं सन्ति। विषयस्य सूक्ष्मता अवगम्यते, परन्तु तत्सर्वमपि अवगमनाय स्थूलदेहः आवश्यकः। स्थूलदेहे एव इन्द्रियाणि तत्तस्थानं प्राप्येव स्वस्य अनुभवं कर्तुं शक्नोति। अतः कदाचित् प्रेतात्मा अपि आगत्य किमपि वक्तुम् इच्छति चेत् तस्य देहम् अधिकृत्य एव वक्तुं शक्नोति। प्रेतात्मा भविष्यवाणी कर्तुं न शक्नोति, आकाशवाणीं कर्तुं न शक्नोति। अस्तु, इदानीम् अवगतं। स्थूल रूपं तद् तु साधनम् एव, आयतनं नास्ति इति आगच्छति। अस्तु अस्तु, भवतु। अस्तु, अतः एवं चेत् सर्वदा भोगः भवति, सुखभोगः वा दुःखभोगः वा सर्वदा भवति एव, किल? चिन्तयतु,
भवती स्वस्य उदाहरणं स्वीकृत्य पश्यतु। भवती सर्वदा अनुभवति वा नानुभवति? सुषुप्त्यां न भवति। सुषुप्त्यां न भवति। अस्तु, विजया भगिनी रामायण यात्रायाम् आसीत्, ततः प्राप्तवती अस्ति इति वार्ता अस्ति, प्रेषितवती। बहु सम्यक्, कदाचित् अनुभवं शृणुमः भगिन्याः कथम् आसीत्। अस्तु, इदानीं मिलामः। धन्यवादः।